46th shloka. Words first. Akirne Nakharaji Kanti Vibhavaihi Nakharaji Kanti Vibhavaihi Udyat Sudha Vaibhavaihi Udyat Sudha Vaibhavaihi. Full line. Akirne Nakharaji Kanti Vibhavaihi, Udyat Sudha Vaibhavaihi. Akirne Nakharaji Kanti Vibhavaihi Udyat Sudha Vaibhavaihi. Adhau tepi Cha Padmaragalalite Hamsavrajairashrite. Full line. Adhau tepi cha Padmaragalalite, Hamsavrajairashrite. Adhau tepi cha Padmaragalalite Hamsavrajairashrite. Nityam Bhakti Vadhuganaischa Rahasi Swechhaviharam Kuru. Full line. Nityam Bhakti Vadhuganaischa Rahasi, Swechhaviharam Kuru. Nityam Bhakti Vadhuganaischa Rahasi Swechhaviharam Kuru. Sthitva Manasa Rajahamsa Girija Nathangri Saudhantare. We'll join. Girija Nathangri Saudhantare. Full line, no comma here. Sthitva Manasa Rajahamsa Girija Nathangri Saudhantare. Sthitva Manasa Rajahamsa Girija Nathangri Saudhantare. With tune. Akirne Nakharaji Kanti Vibhavaihi Udyat Sudha Vaibhavaihi Adhau tepi cha Padmaragalalite Hamsavrajairashrite. Nityam Bhakti Vadhuganaischa Rahasi Swechhaviharam Kuru. Sthitva Manasa Rajahamsa Girija Nathangri Saudhantare. Full shloka. Akirne Nakharaji Kanti Vibhavaihi Udyat Sudha Vaibhavaihi Adhau tepi cha Padmaragalalite Hamsavrajairashrite. Nityam Bhakti Vadhuganaischa Rahasi Swechhaviharam Kuru. Sthitva Manasa Rajahamsa Girija Nathangri Saudhantare. 47th shloka. Words first. Shambhudhyana Vasanta Sangini. We will join. Shambhudhyana Vasanta Sangini Shambhudhyana Vasanta Sangini Hridarame
हृदा रामे अघजीर्णच्छदाः अघजीर्णच्छदाः हृदा रामेघजीर्णच्छदाः हृदा रामेघजीर्णच्छदाः. Full line, no comma here. शम्भुध्यानवसन्तसङ्गिनि हृदा रामेघजीर्णच्छदाः शम्भुध्यान वसन्तसङ्गिनि हृदा रामेघजीर्णच्छदाः स्रस्ता स्रस्ता भक्तिलताच्छटा भक्तिलताच्छटा विलसिताः विलसिताः पुण्यप्रवालश्रिताः पुण्यप्रवालश्रिताः. Full line. स्रस्ता भक्तिलताच्छटा विलसिताः पुण्यप्रवालश्रिताः स्रस्ता भक्तिलताच्छटा विलसिताः पुण्यप्रवालश्रिताः. दीप्यन्ते दीप्यन्ते गुणकोरका गुणकोरका जपवचः पुष्पाणि जपवचः पुष्पाणि सद्वासना. सद्वासना. Full line, no comma. दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासना. दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासना. ज्ञानानन्द ज्ञानानन्द सुधामरन्दलहरी. सुधामरन्दलहरी. We will join. ज्ञानानन्द सुधामरन्दलहरी ज्ञानानन्द सुधामरन्दलहरी. संवित्फलाभ्युन्नतिः संवित्फलाभ्युन्नतिः. Full line. ज्ञानानन्द सुधामरन्दलहरी संवित्फलाभ्युन्नतिः. ज्ञानानन्द सुधामरन्दलहरी संवित्फलाभ्युन्नतिः. Which two? शम्भुध्यानवसन्तसङ्गिनि हृदा रामेघजीर्णच्छदाः शम्भुध्यानवसन्तसङ्गिनि हृदा रामेघजीर्णच्छदाः स्रस्ता भक्तिलताच्छटा विलसिताः स्रस्ता भक्तिलताच्छटा विलसिताः पुण्यप्रवालश्रिताः पुण्यप्रवालश्रिताः. दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासना. दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासना. ज्ञानानन्द सुधामरन्दलहरी ज्ञानानन्द सुधामरन्दलहरी. संवित्फलाभ्युन्नतिः संवित्फलाभ्युन्नतिः. Full shloka. शम्भुध्यानवसन्तसङ्गिनि हृदा रामेघजीर्णच्छदाः स्रस्ता भक्तिलताच्छटा विलसिताः पुण्यप्रवालश्रिताः. दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासना. ज्ञानानन्द सुधामरन्दलहरी संवित्फलाभ्युन्नतिः. 48th श्लोका. नित्यानन्द नित्यानन्द रसालयं रसालयं नित्यानन्द रसालयं नित्यानन्द रसालयं सुरमुनि सुरमुनि स्वान्ताम्बु स्वान्ताम्बु जाताश्रयं. जाताश्रयं. We'll join. सुरमुनि स्वान्ताम्बु जाताश्रयं. सुरमुनि स्वान्ताम्बु जाताश्रयं. Full line, no comma here. नित्यानन्द रसालयं सुरमुनि स्वान्ताम्बु जाताश्रयं. नित्यानन्द रसालयं सुरमुनि स्वान्ताम्बु जाताश्रयं.
स्वच्छं स्वच्छं सद्विजसेवितं सद्विजसेवितं कलुषहृत् कलुषहृत् सद्वासनाविष्कृतं. सद्वासनाविष्कृतं. Full line, no comma here. स्वच्छं सद्विजसेवितं कलुषहृत् सद्वासनाविष्कृतं. स्वच्छं सद्विजसेवितं कलुषहृत् सद्वासनाविष्कृतं. शम्भुध्यान शम्भुध्यान सरोवरं सरोवरं शम्भुध्यान सरोवरं शम्भुध्यान सरोवरं व्रज व्रज मनोहंसावतंस मनोहंसावतंस स्थिरं. स्थिरं. Full line, no comma here. शम्भुध्यान सरोवरं व्रज मनोहंसावतंस स्थिरम्. शम्भुध्यान सरोवरं व्रज मनोहंसावतंस स्थिरम्. किं किं क्षुद्राश्रय क्षुद्राश्रय पल्वल पल्वल भ्रमण भ्रमण सञ्जात सञ्जात श्रमम्. श्रमम्. We will join. क्षुद्राश्रय पल्वल भ्रमण सञ्जात श्रमम्. क्षुद्राश्रय पल्वल भ्रमण सञ्जात श्रमम्. प्राप्स्यसि प्राप्स्यसि. Full line, no comma here. किं क्षुद्राश्रय पल्वल भ्रमण सञ्जात श्रमं प्राप्स्यसि. किं क्षुद्राश्रय पल्वल भ्रमण सञ्जात श्रमं प्राप्स्यसि. नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयम्. नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयम्. स्वच्छं सद्विजसेवितं कलुषहृत् सद्वासनाविष्कृतम्. स्वच्छं सद्विजसेवितं कलुषहृत् सद्वासनाविष्कृतम्. शम्भुध्यान सरोवरं व्रज मनोहंसावतंस स्थिरम्. शम्भुध्यान सरोवरं व्रज मनोहंसावतंस स्थिरम्. किं क्षुद्राश्रय पल्वल भ्रमण सञ्जात श्रमं प्राप्स्यसि. किं क्षुद्राश्रय पल्वल भ्रमण सञ्जात श्रमं प्राप्स्यसि. नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयम्. स्वच्छं सद्विजसेवितं कलुषहृत् सद्वासनाविष्कृतम्. शम्भुध्यान सरोवरं व्रज मनोहंसावतंस स्थिरम्. किं क्षुद्राश्रय पल्वल भ्रमण सञ्जात श्रमं प्राप्स्यसि. 9th श्लोका. आनन्दामृत आनन्दामृत पूरिता पूरिता आनन्दामृत पूरिता आनन्दामृत पूरिता हरपदाम्भोजालवालोद्यता. हरपदाम्भोजालवालोद्यता. Full line, no comma. आनन्दामृत पूरिता हरपदाम्भोजालवालोद्यता. आनन्दामृत पूरिता हरपदाम्भोजालवालोद्यता. स्थैर्योपघ्नम् स्थैर्योपघ्नम् उपेत्य उपेत्य भक्तिलतिका भक्तिलतिका शाखोपशाखान्विता. शाखोपशाखान्विता. Full line. स्थैर्योपघ्नम् उपेत्य भक्तिलतिका शाखोपशाखान्विता. स्थैर्योपघ्नम् उपेत्य भक्तिलतिका शाखोपशाखान्विता. उच्चैर्मानस उच्चैर्मानस कायमान
कायमान पटलीं पटलीं we will join उच्चैर्मानसकायमानपटलीम् उच्चैर्मानसकायमानपटलीम् आक्रम्य आक्रम्य निष्कल्मषा निष्कल्मषा full line उच्चैर्मानसकायमानपटलीं आक्रम्य निष्कल्मषा उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्ट नित्याभीष्ट फलप्रदा फलप्रदा नित्याभीष्टफलप्रदा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता सत्कर्म संवर्धिता with tune आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता स्थैर्योपघ्नम् उपेत्य भक्तिलतिका स्थैर्योपघ्नम् उपेत्य भक्तिलतिका शाखोपशाखान्विता शाखोपशाखान्विता उच्चैर्मानसकायमानपटलीम् उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता सत्कर्म संवर्धिता आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता स्थैर्योपघ्नम् उपेत्य भक्तिलतिका शाखोपशाखान्विता उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता 50th श्लोक सन्ध्यारम्भ सन्ध्यारम्भ विजृम्भितम् विजृम्भितम् we will join सन्ध्यारम्भ विजृम्भितम् सन्ध्यारम्भ विजृम्भितम् श्रुतिशिरः श्रुतिशिरः स्थानान्तराधिष्ठितम् स्थानान्तराधिष्ठितम् we will join श्रुतिशिरस्थानान्तराधिष्ठितम् श्रुतिशिरस्थानान्तराधिष्ठितम् full line no comma here सन्ध्यारम्भ विजृम्भितम् श्रुतिशिरस्थानान्तराधिष्ठितम् सन्ध्यारम्भ विजृम्भितम् श्रुतिशिरस्थानान्तराधिष्ठितम् सप्रेम सप्रेम भ्रमराभिरामम् भ्रमराभिरामम् we join सप्रेम भ्रमराभिरामम् सप्रेम भ्रमराभिरामम् असकृत् असकृत् सद्वासना सद्वासना शोभितम् शोभितम् सद्वासना शोभितम् सद्वासना शोभितम् full line सप्रेम भ्रमराभिरामम् असकृत् सद्वासना शोभितम् सप्रेम भ्रमराभिराममसकृत् सद्वासना शोभितम् भोगीन्द्राभरणम् भोगीन्द्राभरणम् समस्त समस्त सुमनः सुमनः पूज्यम् पूज्यम् will join समस्त सुमनः पूज्यम् समस्त सुमनः पूज्यम् गुणाविष्कृतम् गुणाविष्कृतम् full line no comma भोगीन्द्राभरणम् समस्त सुमनः पूज्यम् गुणाविष्कृतम्
भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे सेवे श्रीगिरिमल्लिकार्जुन श्रीगिरिमल्लिकार्जुन महालिङ्गं महालिङ्गं will join श्रीगिरिमल्लिकार्जुन महालिङ्गं श्रीगिरिमल्लिकार्जुन महालिङ्गं शिवालिङ्गितं शिवालिङ्गितं full line no comma सेवे श्रीगिरिमल्लिकार्जुन महालिङ्गं शिवालिङ्गितं सेवे श्रीगिरिमल्लिकार्जुन महालिङ्गं शिवालिङ्गितं with tune सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितम् सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितम् सप्रेमभ्रमराभिरामम् असकृत् सप्रेमभ्रमराभिरामम् असकृत् सद्वासनाशोभितम् सद्वासनाशोभितम् भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतम् भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतम् सेवे श्रीगिरिमल्लिकार्जुन महालिङ्गं शिवालिङ्गितम् सेवे श्रीगिरिमल्लिकार्जुन महालिङ्गं शिवालिङ्गितम् फुल् श्लोक सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितम् सप्रेमभ्रमराभिरामम् असकृत् सद्वासनाशोभितम् भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतम् सेवे श्रीगिरिमल्लिकार्जुन महालिङ्गं शिवालिङ्गितम्